ओम नमो भगवते रामकृष्णाय। पूर्वत्र सिद्धमिति भगवता पाणिनिना विरचितायाः अष्टाध्याय्याः द्वितीयचरणस्य प्रथमं सूत्रम्। इदम् अधिकारसूत्रम् इति सिद्धान्तः। तस्मात् स्वकीयः अर्थः अस्य सूत्रस्य न भवति। अधिकारसूत्रस्थानि पदानि अन्यस्मिन् सूत्रे अनुवृत्तानि तस्य सूत्रस्य अर्थबोधे सहायकानि भवन्ति इत्येव शास्त्रीया प्रथा वर्तते। एवं पूर्वत्र सिद्धम् इति सूत्रे पदद्वयं पूर्वत्र असिद्धम्। इदं पदद्वयम् उत्तरसूत्रेषु अनुवृत्तं सत् तेषां सूत्राणां पूर्वसूत्रं प्रति असिद्धत्वं साधयति। तस्मात् परसूत्रं प्रति पूर्वमसिद्धम् इति सामान्यतः अस्य सूत्रस्य परसूत्रं पूर्वसूत्रं प्रति असिद्धम् इति सामान्यतः अस्य सूत्रस्य कश्चिद् अर्थः प्रकल्पयितुं शक्यते। इदानीम् इदं सूत्रं तावत् अष्टाध्याय्याम् एकं फलकस्थानीयं सूत्रम् इति मन्यामहे। किं भवति? अस्मात् सूत्रात् पूर्वं प्रथमाध्यायस्य प्रथमचरणस्य प्रथमं सूत्रम् आरभ्य अष्टमाध्यायस्य प्रथमचरणस्य चतुस्सप्ततितमं सूत्रं यावत् एकः भागः, मध्ये पूर्वत्र सिद्धम्, ततः परम् अष्टमाध्यायस्य द्वितीय चरणस्य द्वितीयसूत्रम् अथवा चतुर्थसूत्रम् इति कल्पयामः। तत्र पूर्वत्र सिद्धम् इत्यस्यैव निषेधकं सूत्रद्वयं पुनः अस्ति, तदग्रे विचार्यते। अतः अष्टमाध्यायस्य द्वितीयचरणस्य चतुर्थं सूत्रमारभ्य अष्टमाध्यायस्य चतुर्थपादस्य अष्टषष्टितमसूत्रं यावत् एकः भागः। मध्ये अस्ति पूर्वत्र सिद्धम्। अस्य भागस्य प्रथमाध्यायादारभ्य अष्टमाध्यायस्य प्रथमचरणं यावत् सपादसप्ताध्यायी इति व्यवहारः। सप्तानाम् अध्यायानां समाहारः सप्ताध्यायी। तत्र अष्टमाध्यायस्य प्रथमपादः अपि युक्तः भवति इति सपाद सप्ताध्यायी। अत्र पादत्रयम् इति कृत्वा त्रिपादी। तत्र कथं पूर्वं प्रति परमसिद्धम् इत्युक्ते सपादसप्ताध्यायीं प्रति इदानीम् अष्टमाध्यायस्य द्वितीयचरणस्य षष्ठं सूत्रमिति एवमेव स्वीकृतं केवलं दृष्टान्तरूपेण। सप्तमं सूत्रम् अष्टमं सूत्रम् एवं सपादसप्ताध्यायीगतसूत्राणि प्रति एतानि सर्वाणि अपि सूत्राणि असिद्धानि भवन्ति इति एकः निर्णयः। द्वितीयः निर्णयः तावत् अष्टमाध्यायस्य तृतीयचरणस्य चतुर्थं सूत्रम् इदमपि दृष्टान्तरूपेण स्वीकृतम्। एतत् सूत्रं प्रति अष्टमाध्यायस्य तृतीयचरणस्य पंचमं सप्तमं पंचमं षष्ठं सप्तमम् अष्टमं नवमं दशमम् एवं रीत्या अष्टमाध्यायस्य चतुर्थपादस्य अष्टषष्टितमसूत्रं यावत् सर्वाणि सूत्राणि असिद्धानि भवन्ति। पुनः दृश्यते सपादसप्ताध्यायीं प्रति एतानि सर्वाणि सूत्राणि असिद्धानि। त्रिपाद्यामपि
पूर्वसूत्रं प्रति परसूत्रम् असिद्धं भवति। एतदेव भट्टोजिदीक्षितपादाः लिखन्ति सपादसप्ताध्यायीं प्रति त्रिपाद्य सिद्धा त्रिपाद्यामपि पूर्वं प्रति परमसिद्धम् इति। असिद्धं नाम कथं भवति इति विषये सम्प्रति किञ्चित् विचारं कुर्मः। इदानीं एकस्मिन् प्रसंगे सपादसप्ताध्यायी सूत्रस्यापि प्रवृत्तिर्भवितुमर्हति, त्रिपाद्याः अपि सूत्रस्य प्रवृत्तिं भवितुमर्हति इति चिन्त्यते। यथा राजन् इति प्रातिपदिकात् प्रथमैकवचने सुप्रत्ययः तत्र उकारस्य उपदेशे जनुनासिक इत्यनेन संज्ञा तस्य लोप इति लोपः सुडनपुंसकस्य इति सूत्रेण स इत्यस्य सर्वनामस्थानम् इति संज्ञा वर्तते। ततः परं राजन् स इति दशायां सर्वनामस्थाने चासंबुद्धौ इति सूत्रेण नकारात् पूर्ववर्तिनः अकारस्य उपधागतस्य दीर्घः भवति राजान् स। इदानीम् अस्य सकारस्य राजांस इत्यस्य पदसंज्ञा वर्तते सुप्तिङन्तं पदम् इति सूत्रेण। इदानीं संयोगान्तस्य लोपः इति सूत्रं कथयति संयोगान्तं पदं तदन्तस्य लोपस्यात्। राजांस इति संयोगान्तं पदं तस्य अन्तिमः वर्णः सकारः तस्य लोपः भवितुमर्हति। अत्र हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति सूत्रेण कथ्यते। हल् इत्यस्मात् परं हलन्तं यदङ्गं तस्मात् परं यदि सुतीसि इत्यस्य अपृक्तं हल् अस्ति तर्हि तस्य हलः लोपो भवति। इदानीं राजान् इत्यत्रापि तथैव अस्ति राजान् स। अतः सकारस्य लोपः हल्ङ्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हल् इति सूत्रेणापि प्राप्तः भवति, संयोगान्तस्य लोपः इति सूत्रेणापि प्राप्तो भवति। उभयोर्मध्ये कतरत् सूत्रं प्रवर्तेत तर्हि हल्ङ्याभ्य इति सूत्रं तावत् षष्ठाध्यायस्य प्रथमपादस्य 68तमं सूत्रं सपादसप्ताध्यायीगतं, संयोगान्तस्य लोपः इति तावत् त्रिपादीगतं। सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा वर्तते, अतः इदं सूत्रं नास्ति इव। तस्मात् अनेन एव सूत्रेण सकारस्य लोपः क्रियते, राजान् इति सिद्ध्यति। ततः परं न लोप प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपे राजा इति पदं सिद्धं भवति। अतः किमुच्यते सपादसप्ताध्यायी त्रिपाद्योः सूत्रयोर्मध्ये यदि विरोधः अस्ति तर्हि सपादसप्ताध्यायी एव प्रवर्तते इति अत्र एकम् उदाहरणम्। इदानीं द्वितीयः अंशः भवति त्रिपाद्याः प्रवृत्ते परं सपादसप्ताध्याय्या प्रवृत्तिर्न भवति। उदाहरणार्थं वने एव इति दशायां एचो यव यावः इति सूत्रेण वने इति एकारस्य अयादेशे वनै एव इति भवति। ततः परं लोपशाकल्यस्य इत्यनेन यकारस्य लोपे वन एव इति दशायाम्। इदानीं वन इत्यत्र अकारात् परम् एकारः अस्ति, वृद्धिरेचि इति सूत्रेण अकार एकारयोः वृद्धिसंज्ञकः ऐकारः एकादेशः प्राप्तः अस्ति। किन्तु वृद्धिरेचि इति सूत्रं सपादसप्ताध्यायीगतं सूत्रं षष्ठाध्यायस्य प्रथमपादस्य 88तमं लोपशाकल्यस्य इति त्रिपादीगतं सूत्रं। किमुक्तं त्रिपाद्याः प्रवृत्तेः परं समाने प्रसंगे सपादसप्ताध्याय्या प्रवृत्तिः न भविष्यति। तस्मादत्र वृद्धिरेचि इति सूत्रस्य प्रवृत्तिः न भवति। तृतीयः नियमः त्रिपाद्याः सूत्रेषु यदि परस्परं विरोधः अस्ति तर्हि पूर्वस्य प्रवृत्तिर्भवति परस्य न भवति। उदाहरणार्थं कृ धातुः झि प्रत्ययः
झोन्तः इति अन्तादेशः क्रि अन्ति क्रि उ अन्ति ततः परं गुणे कर उ अन्ति ततः परं अकारस्य उकारे कुरु अन्ति अनन्तरम् अत्र उकारस्य इको यणचि इत्यनेन वकारादेशे कुर्वन्ति इति दशा। इदानीम् अस्य नकारस्य नश्चापदान्तस्य झलि इत्यनेन अनुस्वारादेशः प्राप्नोति। आत्कुप्वाङ्नुं व्यवायेति इति सूत्रेण णत्वं प्राप्नोति। इदानीम् अत्र रेफः वर्तते, ततः परं वकारः अकारः अस्ति, ततः परं नकारः अस्ति। अतः रेफ नकारयोर्मध्ये वकार अकारयोः अटोः व्यवधानमस्ति। तस्मात् अत्कुप्वाङ्नुं व्यवायेति इति सूत्रस्यापि प्रवृत्तिरत्र भवितुमर्हति। नश्चापदान्तस्य झलि इत्यनेन नकारस्य अनुस्वारादेशोऽपि भवितुमर्हति। इदानीं तयोर्मध्ये नश्चापदान्तस्य झलि इति सूत्रं त्रिपादीगतं पूर्वसूत्रम्, आत्कुप्वाङ्नुं व्यवायेति इत्यपि त्रिपादीगतं परसूत्रम्। तत्र त्रिपाद्याः सूत्रेषु विरोधे पूर्वस्यैव प्रवृत्तिः, परस्य न। अतः नश्चापदान्तस्य झलि इत्यनेन अनुस्वारादेशः क्रियते। अनुस्वारादेशे कृते अनुस्वारस्य ययि परसवर्णः इत्यनेन अनुस्वारस्य परसवर्णादेशः तकारस्य सवर्णः अनुनासिकः नकारः आदेशः भवति। इदानीम् अत्र यथा कुर्वन्ति इति स्थितिरासीत् अत्रापि तथैव अस्ति। सम्प्रति तु अनुस्वारस्य ययि परसवर्णः इत्यनेन सूत्रेण अनुस्वारस्य नकारादेशे कृते पुनः अट्कुप्वाङ्नुं व्यवायेति इत्यस्य प्रवृत्तेः प्रसङ्गः अस्ति। यतः रेफात् परं वकार अकारयोर्व्यवधानं नकारः ततः परं वर्तते। किन्तु त्रिपाद्याः परसूत्रम् अनुस्वारस्य ययि परसवर्णः तस्य प्रवृत्तेः परं तस्मिन्नेव प्रसङ्गे पुनः पूर्वसूत्रस्य प्रवृत्तिर्नास्ति। अयं चतुर्थो नियमः इति चिन्तिताम्। तर्हि प्रथममुक्तं सपादसप्ताध्यायी त्रिपाद्योर्मध्ये यदि विरोधः तर्हि सपादसप्ताध्यायी प्रवर्तते। सपादसप्ताध्यायी त्रिपाद्याः प्रवृत्तेः परं पुनः सपादसप्ताध्यायी तस्मिन् प्रसङ्गे न प्रवर्तते। त्रिपाद्याः सूत्रेषु विरोधे पूर्वसूत्रं प्रवर्तते, नियमत्रयम्। इदानीं चतुर्थः नियमः, त्रिपाद्यां परसूत्रस्य प्रवृत्तेः अनन्तरं पूर्वसूत्रस्य प्रवृत्तिर्न भविष्यति। अतः अत्र नकारस्य मूर्धन्यादेशः न भवति। एवं अष्टाध्याय्याः यत् अन्तिमं सूत्रम् अ इति अष्टमाध्यायस्य चतुर्थचरणस्य 68तम सूत्रम्, तत् सूत्रं त्रिपाद्यां पूर्वाणि यानि सूत्राणि सन्ति तानि प्रति असिद्धम्, सपादसप्ताध्यायी गतानि सूत्राणि प्रति अपि असिद्धम्। अर्थात् अ इति सूत्रं तस्य पूर्वतनानि सर्वाणि सूत्राणि प्रति असिद्धमस्ति। अस्य सूत्रस्य अयमर्थो भवति, विवृत प्रयत्न विशिष्टस्य अकारस्य स्थाने संवृत प्रयत्न विशिष्टः अकारः आदेशः भवति। इदानीं यदि तावत् इदं सूत्रम् अन्य सूत्राणि प्रति सिद्धं स्यात् तर्हि किं भवेत्? विद्या अस्ति इति दशायाम् अस्य अकारस्य विवृतस्य संवृत आदेशो भवति। संवृत आदेशः भवति चेत् आकारस्य अकारस्य च प्रयत्नः भिद्यते। आकारस्य विवृतः अकारस्य संवृतः, तेन तुल्यास्य प्रयत्नमिति सूत्रानुसारम् आकार अकारयोः परस्परं सवर्ण संज्ञा न भवति। सवर्ण संज्ञा भावे अपस्तवर्णे दीर्घः इत्यनेन आकार अकारयोः स्थाने एकः दीर्घः आकारः आदेशः न भवति, विद्यास्ति इति रूपं न सिद्ध्यति। अतः किं क्रियते? सर्वाणि सूत्राणि यदा
अष्टाध्याय्याः प्रवृत्तानि ततः परमेव इदं सूत्रं प्रवर्तते। इदं सूत्रं कदा आगच्छति? यदा सर्वाणि अपि सूत्राणि अष्टाध्याय्याः प्रवृत्तानि सन्ति, ततः परम् इदं सूत्रम् आगत्य कुत्रचिदपि अकारः अस्ति चेत् तस्य विवृतस्य संवृतम् आदेशं कृत्वा निवर्तते। एतदेव भट्टोजीदीक्षितपादाः कथयन्ति। अस्य नाम अ इति सूत्रस्य अष्टाध्यायीं सम्पूर्णां प्रति असिद्धत्वात्। कथं अष्टाध्यायीं सम्पूर्णां प्रति असिद्धम् इति अस्माभिः दृष्टं। प्रक्रियादशायां नाम यावत्पर्यन्तं सूत्राणां प्रवृत्तिः भवति तावत्पर्यन्तम् अकारस्य विवृतत्वम् अस्ति एव। तेन आकारेण सह अकारस्य सवर्णसंज्ञा तिष्ठति कियत्पर्यन्तं? यावत्पर्यन्तं सूत्राणां प्रवृत्तिः। यावता सर्वेषां सूत्राणां प्रवृत्तिः सम्पन्ना, ततः परम् अ इति सूत्रमागत्य अकारस्य संवृतमादेशं करोति। तेन प्रयोगदशायाम्, अर्थात् यत्र सूत्रस्य प्रवृत्तेः पुनः प्रसंगः नास्ति, यत् परिनिष्ठितं रूपं, तत्र अकारः संवृतः। प्रक्रियादशायां तन्नाम यदा रूपं परिनिष्ठितं नास्ति, यदा रूपस्य इतोपि सूत्राणां प्रवृत्ति प्रसंगः वर्तते, तावत्पर्यन्तं तु अकारः विवृतः तिष्ठति। एवञ्च चत्वारः नियमाः अस्माभिः पूर्वत्र सिद्धम् इत्यनेन प्राप्ताः। सपादसप्ताध्यायी त्रिपाद्योः विरोधे सपादसप्ताध्यायी प्रवर्तते। त्रिपाद्याः प्रवृत्ते परं सपादसप्ताध्यायी न प्रवर्तते। त्रिपाद्याः सूत्रयोर्विरोधे पूर्वं प्रवर्तते, परं न प्रवर्तते। त्रिपाद्यामपि परसूत्रस्य प्रवृत्तेरनन्तरं पूर्वसूत्रं न प्रवर्तते इति सामान्यतः अस्य सूत्रस्य अर्थः अथवा अस्य सूत्रस्य कृत्यम्। इदानीं वयम् अन्यं प्रसंगं प्रविशामः। सम्प्रति प्रश्नः भवति, इदं सूत्रं कीदृशं सूत्रम्? तत्र संज्ञासूत्रं भवितुं नार्हति, संज्ञा न विहिता। अत्र किमपि नैव विधीयते, अतः विधिसूत्रमपि न, नियमसूत्रमपि न, अतिदेशसूत्रमपि भवितुं नार्हति, यतः न किमपि अत्र अतिदिश्यते अनेन सूत्रेण। तर्हि इदं सूत्रम् अधिकारसूत्रम् उत परिभाषासूत्रं भवितुम् अर्हति। तत्र वदति, इदं सूत्रम् अधिकारः उत परिभाषा, परिभाषा इत्येव स्वीक्रियताम् इति पूर्वपक्षी आशंकते। यदि इदं सूत्रं परिभाषासूत्रम् इति स्वीकृतं भवति, तर्हि अस्य सूत्रस्य सम्पूर्णाम् अष्टाध्यायीं व्याप्य प्रवृत्तिः स्यात्। परिभाषा किञ्चित् लिङ्गं दृष्ट्वा प्रवर्तते। यथा इको गुणवृद्धिः इति सूत्रं प्रवर्तते, गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधानं येन सूत्रेण क्रियते तस्मिन् सूत्रे, तन्नाम गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधानम्। इको गुणवृद्धिः इति सूत्रस्य लिङ्गं, तल्लिङ्गं दृष्ट्वा इको गुणवृद्धिः इति सूत्रं प्रवर्तते। एवं पूर्वत्रासिद्धम् इति परिभाषा चेत् तदपि किमपि लिङ्गं दृष्ट्वैव प्रवर्तिष्यते। तच्च लिङ्गं किं स्यात्? तर्हि पूर्वत्र असिद्धम् इति उच्यते, पूर्वं प्रति परमसिद्धम्। अतः यत्र कुत्रापि सूत्रयोर्मध्ये पूर्वापरत्वभावसम्बन्धः भविष्यति, पौर्वापर्यसम्बन्धः भविष्यति, तत्रैव इयं परिभाषा प्रवर्तते। अतः सर्वमपि परसूत्रम्, अष्टाध्याय्यां सर्वमपि परसूत्रं पूर्वं प्रति असिद्धं स्यात्। अस्तु, तेन किं भवति? तेन तैः इति रूपं न सिद्ध्येत्। तत्र तद् शब्दात् भिस् प्रत्ययः क्रियते।
तृतीयायां बहुवचने। तदिति शब्दः त्यदादिगणे पठितः। अतः त्यदादीनाम् अह इति सूत्रेण अत्र दकारस्य स्थाने अकारः अन्तादेशः भवति। अतो गुणे इत्यनेन अकारद्वयोर्मध्ये परः अकारः शिष्यते, एकादेशः भवति। तभिस् इति दशायाम् अतो भिस ऐस् इत्यनेन ऐसादेशे ततः परं वृद्धौ तैस् तैः इति रूपं सिद्ध्यति। अत्र त्यदादीनाम् अह इति सूत्रेण अकारस्य विधानं क्रियते, अकारस्य अन्तादेशः क्रियते। तच्च सूत्रं सप्तमाध्यायस्य द्वितीयपादस्य 2अधिकशततमं सूत्रम्। तस्य प्रवृत्तस्य सूत्रस्य प्रवृत्तेः परं तस्मिन्नेव प्रसंगे अथवा त्यदादीनाम् अह इति सूत्रेण विहितम् अकारमेव निमित्तीकृत्य अतो भिस ऐस् इति प्रवर्तते। अतो भिस ऐस् इति सप्तमाध्यायस्य प्रथमपादस्य 9मं सूत्रम्। इदानीं यदि पूर्वं प्रति परम् असिद्धं स्यात् तर्हि त्यदादीनाम् अह इति सूत्रस्य प्रवृत्तेः परं तस्मिन्नेव प्रसंगे अथवा त्यदादीनाम् अह इति विहितेन कार्येण निमित्तभूतेन अतो भिस ऐस् इति पूर्वसूत्रं न प्रवर्तिष्यते इति परिभाषा पक्षे तैः इत्यादि रूपाणि न सिद्ध्येयुः। अतः इदं सूत्रम् अधिकारसूत्रमेव इति अंगीकर्तव्यं भवति। अनन्तरम् अयं प्रश्नः उपतिष्ठते। इदानीम् असिद्धम् असिद्धम् इत्युच्यते खलु। किम् असिद्धं? सूत्रम् असिद्धम् उत सूत्रेण विहितं कार्यम् असिद्धम्? सूत्रेण विहितं कार्यम् असिद्धम् इत्येव स्वीक्रियताम्। किमर्थं सम्पूर्ण सूत्रमेव असिद्धम् इति स्वीकुर्वन्ति इति पूर्वपक्षी आशङ्कते। तेन किं भवति? वने एव इत्यत्र एचो यवायावः इत्यनेन अयादेशः क्रियते एकारस्य, ततः परं लोपशाकल्यस्य इत्यनेन यकारस्य लोपे कृते वन एव इति दशायां वृद्धिरेचि इति सूत्रस्य प्रवृत्तिम् आशङ्कते। तत्र लोपशाकल्यस्य इति सूत्रेण विहितः यकारलोपः असिद्धः इति कृत्वा वृद्धिरेचि इति न प्रवर्तते। अतः लोपशाकल्यस्य इति सूत्रेण विहितस्य यकारलोपस्य एव असिद्धत्वं भवतु, यकारलोपः एव असिद्धः भवतु। किमर्थं तावत् लोपशाकल्यस्य इति सूत्रमेव असिद्धम् इति भवान् मन्यते इति पूर्वपक्षी आशङ्कते। तत्र एवं वदामः। इदानीं मनस् रथः इति दशायां ससजुषो रुः इति सूत्रेण सकारस्य स्थाने रु इति आदेशः भवति। रु इत्यस्य उकारस्य उपदेशे जनुनासिक इति संज्ञायां र इति तिष्ठति। इदानीं हसिच इति सूत्रेण रेफस्य उत्वं प्राप्नोति। रोरि इति सूत्रेण अस्यैव रेफस्य लोपः प्राप्नोति। तयोर्मध्ये हसिच इति षष्ठाध्यायस्य प्रथमपादस्य 14अधिकशततमं सूत्रम्, रोरि इति अष्टमाध्यायस्य तृतीयपादस्य 11अधिकशततमं सूत्रम्। तयोर्मध्ये रोरि इति त्रैपादिकं, हसिच इति सपादसप्ताध्यायीगतं सूत्रम्। तर्हि अत्र किं प्रवर्तिष्यते? कार्यासिद्धत्वपक्षे, अर्थात् सूत्रं तु अस्ति, सूत्रेण कृतं कार्यम् असिद्धम् इति स्वीक्रियते। तर्हि सूत्रस्य प्रवृत्तौ तु बाधा नास्ति। तर्हि अत्र विप्रतिषेधे परं कार्यम् इति रीत्या अस्मिन् प्रसंगे रोरि इत्येव सूत्रं प्रवर्तिष्यते। रोरि इति सूत्रं यदि प्रवर्तेत तर्हि किं स्यात्? रोरि इति सूत्रं यदि प्रवर्तेत तर्हि रेफस्य लोपे कृते ततः परं रेफलोपः असिद्धः चेदपि
हसि च इति सूत्रस्य प्रवृत्तिः न भविष्यति। किमर्थम् इत्युक्ते हसि च इत्यनेन रेफस्य स्थाने उकारः विधीयते। इदानीं रोरि इति सूत्रेण रेफस्य लोपः यदि भविष्यति तर्हि रेफ एव नास्ति, यं दृष्ट्वा हसि च इति प्रवर्तेत। तस्मात् रोरि इत्यस्य प्रवृत्तिः यदि भविष्यति तर्हि मनोरथः इति रूपं न सिद्ध्येत्, अनिष्टापत्तिः। मनर्रथः ततः परं रेफस्य लोपे मनरथः ततः परं ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन सूत्रेण रेफात् पूर्ववर्तिनः अकारस्य दीर्घे कृते मनारथः इति रूपम् अनिष्टं सिद्ध्यति, मनोरथः इति इष्टं न सिद्ध्यति। अतः अत्र शास्त्रमेव सूत्रमेव असिद्धम् इति मन्यते। तेन रोरि इति सूत्रमेव हसि च इत्यस्य दृष्ट्या असिद्धम् इति कृत्वा हसि च इत्येव प्रवर्तते, मनोरथ इति सिद्ध्यति। अदस् शब्दादपि एवमेव। अदस् शब्दात् चतुर्थ्याम् एकवचने अदस् मे नकारस्य लशक्वतद्धिते इति संज्ञा प्रत्यलोप इति लोपः, यदादीनाम् अह इति सकारस्य स्थाने अकारः अतो गुणे इत्यनेन पररूपम् अद ए इति दशायाम् अकारान्तादङ्गात् अकारान्तात् सर्वनाम्नः परस्य ए इत्यस्य ने इत्यस्य स्मै आदेश प्राप्नोति, सर्वनाम्नः स्मै इति सूत्रेण। अतः अत्र स्मै आदेश प्राप्तः। अदसोसेर् धातु दोमः इति त्रिपादीगतसूत्रेण दकारस्य मकारः दकारोत्तरवर्तिनः अकारस्य उकारश्च प्राप्नोति, अमु इति स्यात्। इदानीम् अनयोर्मध्ये सर्वनाम्न स्मै अदसोसेर् धातु दोमः अनयोर्मध्ये किं प्रवर्तेत? यदि सूत्रं न असिद्धं, त्रैपादिकं सूत्रं न असिद्धं, तर्हि इदमेव परसूत्रम् इदमेव प्रवर्तते। इदमेव प्रवर्तते चेत् अमु ए इति दशायाम् इदानीम् अकारान्तम् अङ्गं नास्ति, अतः सर्वनाम्न स्मै इत्यपि न प्रवर्तिष्यते। अतः शास्त्रमेव सूत्रमेव असिद्धम् इति मन्तव्यम्। तत्र एवम् उच्यते। मनोरथः इत्यत्र पश्यन्तु, मनसरथ इत्यत्र मनरुरथः मनर्रथ इति दशायां रेफस्य लोपः यदि क्रियते तर्हि रेफलोपस्य असिद्धत्वे साधिते अपि रेफलोपस्य असिद्धत्वे साधिते अपि उकारस्य स्थानीभूतः रेफः न प्रत्यावर्तते। तत्र देवदत्त हन्त्रिहत न्यायः इति कश्चन न्यायः अत्र उदाह्रियते। देवदत्त हन्त्रिहत न्यायो नाम देवदत्तं यज्ञदत्तः हतवान्। इदानीं यज्ञदत्तोऽपि राजाज्ञया मारितः, तर्हि यज्ञदत्तस्य मरणात् परं यज्ञदत्तेन हतः देवदत्तः पुनः जीवति वा न जीवति? देवदत्तस्य हन्तरि हतेपि देवदत्तस्तु पुनः न जीवति। अतः रेफलोप कृतश्चेत् रेफलोप विधायकं सूत्रं रेफलोप साधनात् परम् असिद्धं चेदपि रेफलोपस्तु यथावत् तिष्ठति, रेफः न प्रवर्तते। यदि रेफः नास्ति तर्हि रेफस्थानकः इकारोऽपि न भविष्यति। अतः उच्यते स्थानिनः अभावादेव आदेशः अपि न भविष्यति। तस्मात् अत्र शास्त्रमेव असिद्धम् इति सिद्धान्तः, न तु कार्यमसिद्धम् इति मन्यते। अत्र भाष्यकाराणाम् इदं वचनमपि उदाहर्तुं शक्नुमः। तत्र भाष्यकाराः कथयन्ति, वस्तुतः वार्तिकमिदं पूर्वत्रासिद्धे नास्ति विप्रतिषेधः अभावादुत्तरस्य। इदं वार्तिकं, तस्य व्याख्यानावसरे भाष्यकाराः कथयन्ति पूर्वत्रासिद्धे नास्ति विप्रतिषेधः। किं कारणम्? अभावादुत्तरस्य। भाष्यकाराः कथयन्ति पूर्वत्रासिद्ध प्रकरणे उत्तरसूत्रं नास्ति एव, उत्तरसूत्रस्य अभावः एव। अत्र सूत्रस्यैव अभावो भवति। अभावः नाम अत्र असिद्धत्वादेव अभावः इति स्वीक्रियते।
अतः भाष्यकारस्य मते अपि भाष्यकाराणां मते अपि अत्र सूत्रस्य अभाव एव दृश्यते, न तु सूत्रमस्ति तेन कृतं कार्यमसिद्धम् इति भाष्यकारैः उक्तम्। द्वयोर्हि सावकाशयोः समवस्थितयोः यदि द्वे सूत्रे उपस्थिते स्तः तयोः सावकाशत्वे तत्र विप्रतिषेधो भवति। अत्र तु द्वयोः सूत्रयोः उपस्थितिरेव नास्ति इति भाष्यकारस्य मतं। कुत्र? अत्र हसि च रोरि इति सूत्रद्वयमपि अस्ति चेत् विप्रतिषेधप्रसङ्गः खलु। भाष्यकाराणां मते इदं सूत्रं नास्ति एव एतस्य दृष्ट्या, सर्वनाम्नस्मै इत्यस्य दृष्ट्या इदं सूत्रं नास्ति एव, अतः विप्रतिषेधस्यापि प्रसङ्गो नास्ति। इदानीम् इदं सूत्रं नास्ति इत्यस्य किं तात्पर्यं? सूत्रम् असिद्धमस्ति, अतः सूत्रमेव असिद्धम् इति तत्र सिद्धान्त्यते। इदानीं त्रिपाद्यां त्रिपादीसूत्राणि सपादसप्ताध्यायीं प्रति असिद्धानि इति वयं वदामः, किन्तु तत्र त्रिपाद्यामपि संज्ञासूत्राणां परिभाषासूत्राणां च प्रवृत्तिर्भवति। सपादसप्ताध्याय्यामेव संज्ञाः परिभाषाश्च उक्ताः, किन्तु संज्ञानां परिभाषाणां च सपादसप्ताध्याय्यां पठितानाम् अपि त्रिपाद्यां प्रवृत्तिर्भवति। संज्ञासूत्रदृष्ट्या परिभाषासूत्रदृष्ट्या त्रिपाद्याः असिद्धत्वम् इत्थं न सिद्ध्यति। तत्र तेषां दृष्ट्या तु त्रिपादी पठितानां सूत्राणां न असिद्धता। अत्र कार्यकालं संज्ञापरिभाषम् इति काचन परिभाषा अपि वर्तते, तस्याः परिभाषायाः पुनः पृथगेव आलोचनं कर्तव्यमस्ति। अतः यद्यपि संज्ञासूत्राणि परिभाषासूत्राणि च त्रिपाद्य सपादसप्ताध्याय्यां पठितानि, अथापि तानि सूत्राणि तु त्रिपाद्यां प्रवर्तन्ते। अतः त्रिपाद्यां यत्र यत्र संज्ञावाचकपदानि दृश्यन्ते, यत्र यत्र परिभाषाणाम् अपेक्षा वर्तते, तत्र तत्र तानि संज्ञासूत्राणि तानि परिभाषासूत्राणि उपतिष्ठन्ते इति ज्ञातव्यम्। इदानीं पूर्वत्र सिद्धम् इत्यस्य निषेधकसूत्रद्वयं भगवता पाणिनिना एव उच्चारितम्। निषेधकसूत्रद्वयमिति अनुक्त्वा वयम् एवं वदामः, एकं सूत्रं तावत् नियामकम्, अपरं सूत्रं निषेधकम्। नियामकं नाम इदानीम् अष्टमाध्यायस्य द्वितीयपादस्य द्वितीयं सूत्रमिदं नलोपसुप्स्वरसंज्ञातुग्विधिषु कृति। अनेन सूत्रेण उच्यते नकारस्य लोपः यः भवति। नकारस्य लोपो नाम नलोप प्रातिपदिकान्तस्य इति सूत्रेण विहितः यः नलोपः, सः सुग्विधौ स्वरविधौ संज्ञाविधौ कृतितुग्विधौ च असिद्धः भवति, अन्यत्र सिद्धः। अस्य सूत्रस्य इदं फलं राजाश्वः इत्यत्र राजन् अश्व इति दशायां नलोप प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपे कृतेपि सः लोपः असिद्धः न भवति। नलोप प्रातिपदिकान्तस्य त्रैपादिकं सूत्रम्, अतः तत्र राजन् अश्व इति दशायां नकारस्य लोपे कृते ततः परं पुनः सपादसप्ताध्यायी सूत्रस्य प्रवृत्तिः तत्र न स्यात्। किन्तु नलोपसुप्स्वरसंज्ञातुग्विधिषु कृति इति सूत्रस्य सत्वात् राजान् अश्व इत्यत्र नकारस्य लोपात् परमपि अकस्तवर्णे दीर्घ इति सूत्रस्य प्रवृत्तिः तत्र भवति इति फलं राजाश्वः इति सिद्ध्यति। एतस्य सूत्रस्य विस्तारेण चर्चां तु वयं तत्र परिहरामः। अनन्तरम् इदं सूत्रमस्ति नमुने इति। अमुना इति रूपस्य सिद्ध्यर्थम् इदं सूत्रं प्रवर्तते। तत्र नाभावः क्रियते आङोना स्त्रियाम् इति सूत्रेण। टा इत्यस्य तृतीयायाम् एकवचने यः टा इति प्रत्ययः तस्य स्थाने ना इति आदेशः क्रियते। तत्र अदसोसेर् धातुदोमः इति सूत्रेण अदस शब्दस्य अमु इति यावत् जायते ततः परम् आङोना स्त्रियाम् इत्यनेन टा इत्यस्य ना आदेशे कृते अमुना इति सिद्ध्यति।
तत्र वस्तुतः आङो नास्त्रियाम् इति प्रवर्तते वा न वा इति शङ्का, यतः आङो नास्त्रियाम् इति सपादसप्ताध्याय्यां मू भावस्तु अदसोसेर् धातुदोमः इति त्रैपादिकेन सूत्रेण विधीयते। यतः एतत् सूत्रम् अदसोसेर् धातुदोमः इति आङो नास्त्रियाम् इत्यस्य दृष्ट्या असिद्धम् इति कृत्वा अमुना इति न सिद्ध्येत्, तत् साधनार्थं नमुने इति सूत्रं भगवता पाणिनिना कृतम्। इदं तु पूर्वत्र सिद्धम् इत्युक्ते निषेधकमस्ति, इदं च नियामकमस्ति, तत्र संकोचं करोति। नलोपः एवमेव असिद्धः, तत्र पुनः कथयति एतेषु नलोपः असिद्धः, तन्नाम अन्यत्र सिद्धः इति संकोचं करोति। इति साक्षात् भगवता पाणिनिना एव पूर्वत्र सिद्धम् इत्यस्य क्वचित् संकोचः, क्वचित् निषेधः सूचितः वर्तते। एतदतिरिक्तानि अपि कानिचन स्थलानि सन्ति, येषु स्थलेषु पूर्वत्रासिद्धम् इति न प्रवर्तते। पूर्वत्रासिद्धम् इति ये नियमाः, चत्वारः नियमाः अस्माभिः आरम्भे उक्ताः, सा सपादसप्ताध्यायी त्रिपाद्योर्विरोधे अथवा त्रिपाद्योः प्रवृत्ते परं सपादसप्ताध्यायी प्रवृत्तिः न इत्यादि तेषां संकोचः क्रियते। तत् साक्षात् भगवता पाणिनिना नोच्चारितं, किन्तु अस्माभिः ज्ञायते। तान् अंशान् सम्प्रति परिशीलयामः। अत्र एषा प्रक्रिया पूर्वमपि दृष्टा अस्ति। अत्र ससजुषोरुः इति त्रैपादिकेन सूत्रेण सकारस्य रुत्वं क्रियते, तस्य रोः स्थाने हसिच इति सपादसप्ताध्यायी सूत्रेण उत्वं क्रियते। किन्तु अस्माभिः पूर्वमुक्तं त्रिपाद्याः प्रवृत्तेः परं तस्मिन्नेव प्रसंगे पुनः सपादसप्ताध्यायी न प्रवर्तते। अत्र कथं? यदि अत्र हसिच इति न प्रवर्तते तर्हि मनोरथः इति रूपं न सिद्ध्येत्। अत्र किमस्ति? हसिच अतोरोरप्लुतादप्लुते इत्यत्र रोः इति स्थानी निर्देशः कृतः। अयं च रु इति यः वर्तते तस्य ससजुषोरुः इत्यनेन कृतं रुं विना गतिर्नास्ति। नाम अन्यः रुः न लभ्यते, उकारानुबन्ध विशिष्टः रेफः रु न लभ्यते। अतः यदि अस्मिन् प्रसंगे, नाम ससजुषोरुः इति सूत्रेण यत्र रुत्वं विहितं तं विना अन्यस्मिन् प्रसंगे हसिच अतोरोरप्लुतादप्लुते इति सूत्रयोः प्रवृत्तिरेव न संभवति। अतः एतत् सूत्रद्वयमेव व्यर्थं स्यात् यदि अत्र न प्रवर्तेत। तस्मात् हसिच अतोरोरप्लुतादप्लुते इति सूत्रदृष्ट्या रुत्वविधिः सिद्धः। नाम अत्र वयम् एवं वदामः, यदि पूर्वविधिं प्रति परसूत्रं निमित्तं जनयति, पूर्वविधेः च इदं निमित्तं विना प्रयोगः न संभवति, तर्हि त्रिपादीगतं परमपि असिद्धं न भवति, सिद्धमेव भवति। अत्र काशिकाचार्याः कथयन्ति रुत्वमपि आश्रयात् सिद्धं, पूर्वत्रासिद्धम् इति असिद्धं न भवति। तस्य व्याख्यानावसरे न्यासकारः कथयन्ति एवम्, अत्र कथयति यदि रुत्वम् असिद्धं स्यात्, यदि रुत्वम् असिद्धं स्यात् तदा स्थानित्वेन रोः आश्रयणम् अनर्थकं स्यात्। कुत्र? अतोरोरप्लुतादप्लुते इति रोः इत्यस्ति खलु, तत्र स्थानित्वेन रोः आश्रयणं कृतं, तदनर्थकम्। कस्यचित् उकारानुबन्ध विशिष्टस्य रोः असम्भवात्। ससजुषोरुः इति सूत्रेण विहितः यः रु, तं विना अन्यः उकारानुबन्ध विशिष्टः रुः न संभवति। तस्मात् आश्रयादेव रोः असिद्धत्वं नास्ति। सिद्धान्तकौमुदीकाराः अपि भट्टोजीदीक्षितपादाः कथयन्ति उत्वं प्रति रुत्वस्य असिद्धत्वं तु न भवति, रुत्वम् अनूद्य उत्वविधेः सामर्थ्यात्। तर्हि इदमेकं स्थानं यत्र त्रिपादी सपादसप्ताध्यायी दृष्ट्या असिद्धा न भवति। नाम केवलम् उत्वे कर्तव्ये रुत्वं सिद्धमित्येव वक्तव्यम्, अन्यानि सर्वाणि सूत्राणि सिद्धानि इति न। अयमेकः प्रसंगः यत्र नियमस्य संकोचः। अत्र
काष्ठतक्ष स हल्ङ्याभ्यो दीर्घात् सुतिस्य वृत्तं हल् इति सकारस्य लोपः क्रियते। काष्ठतक्ष इति दशायां पदान्ते संयोगः अस्ति तकार शकारयोः। संयोगान्तस्य लोप इति सूत्रस्यापि प्रवृत्तिरस्ति। स्कोस् संयोगाद्योरन्ते च इत्यस्यापि प्रवृत्तिरस्ति। अनयोर्मध्ये स्कोस् संयोगाद्योरन्ते च इति सूत्रं परसूत्रं, संयोगान्तस्य लोप इति पूर्वसूत्रं। नियमानुसारं पूर्वसूत्रमेव प्रवर्तते, इदं सूत्रं न प्रवर्तते। किन्तु स्कोस् संयोगाद्योरन्ते च इति सूत्रं तावत् अपवादसूत्रं। कथं ज्ञायते? यतः इदं सूत्रं निरवकाशं। निरवकाशं नाम इदं सूत्रं कुत्र प्रवर्तते? यत्र तावत् अन्ते पदान्ते सकार ककारादिक संयोगः वर्तते। नाम पदान्ते संयोगः, तस्य संयोगस्य आदौ ककारो वा षकारो वा सकारो वा अस्ति। इदानीं यत्र पदान्ते संयोगः अस्ति, आदौ ककारो भवतु वा सकारो भवतु वा, तत्र संयोगान्तस्य लोप इति सूत्रस्यापि प्रवृत्तिर्भविष्यति। एवञ्च यत्र यत्र अस्य सूत्रस्य प्रवृत्तिः सम्भवेत्, सर्वत्र संयोगान्तस्य लोप इति सूत्रस्य प्रवृत्तिः सम्भवति। तर्हि स्कोस् संयोगाद्योरन्ते च इति सूत्रस्य प्रवृत्तौ अवकाशः नास्ति। तस्मात् अयं निरवकाशो विधिः। निरवकाशः अपवादो भवति। अपवादः परः अपि न असिद्धः। तत्र वार्तिककाराः कथयन्ति अपवादो वचनप्रामाण्यात्। पूर्वं यथा उक्तं तथैव यदि एतत् सूत्रं बाधित्वा इदमेव प्रवर्तते अथवा इदं सूत्रम् एतद्दृष्ट्या असिद्धं स्यात्, स्कोस् संयोगाद्योरन्ते च इति संयोगान्तस्य लोप इत्यस्य दृष्ट्या असिद्धः स्यात्, तर्हि स्कोस् संयोगाद्योरन्ते च इति सूत्रस्य निर्माणमेव अनर्थकं स्यात्। भगवतः पाणिनेः वचनम् अनर्थकं स्यात्। अतः अपवादः परः अपि सिद्धः, असिद्धः न। एवं रामान् इत्यत्र रेफ नकारयोर्मध्ये आ म आ इति वर्णत्रयस्य व्यवधानं। तत्र आ इति अट्, म इति पवर्गः। तर्हि अट्कुप्वाङ्गुं व्यवायेपि इत्यनेन नकारस्य णत्वं प्राप्नोति, पदान्तस्य इत्यनेन निषेधो भवति। अट्कुप्वाङ्गुं व्यवायेपि इति सूत्रं तावत् द्वितीयसूत्रमस्ति, पदान्तस्य इति 37तमं सूत्रमस्ति, समानपादस्य उभयं प्रतिपादितं। तर्हि परसूत्रमसिद्धम् इत्युक्ते अट्कुप्वाङ्गुं व्यवायेपि इत्येव प्रवर्तते। णत्वं स्यात्, निषेधः न स्यात्, तथा न। निषेधसूत्रं परसूत्रमस्ति चेदपि विधिदृष्ट्या असिद्धं न भवति। विधिसूत्रात् परमेव निषेधसूत्रं वदति भगवान् आचार्यः पाणिनिः। अयं तस्य आचारः। निषेधसूत्रोच्चारणं विधिसूत्रोच्चारणात् परमेव करोति भगवान् पाणिनिः, प्रमाणभूत आचार्यः। इमम् आचारं स त्रिपाद्यामपि रक्षति। अत एव आचारः इति उच्यते। यदि भिन्नं भिन्नं सर्वत्र परिवर्तते तर्हि आचारः इति वक्तुं न शक्यते। एवञ्च अत्र निषेधसूत्रं परमस्ति चेदपि विधिसूत्रं प्रति तत् सिद्धमेव मन्तव्यम्। निषेधाश्च बलीयांसः इति वचनमस्ति। प्रकल्प्य चापवाद विषयं तथा उत्सर्ग प्रवर्तते इत्यादिकम् अत्र अनुसन्धेयमस्ति। इदं चतुर्थं स्थानं। द्रुहधातोः लुट् प्रथमपुरुष एकवचने एवं प्रक्रियां कृत्वा द्रोहता इति जातं। ततः परम् एतावत्पर्यन्तं सपादसप्ताध्यायी सूत्रेण साधितं। ततः परं त्रिपाद्यां प्रवेशः। द्रोघ बाद्मुह मुह श्मुह श्निहाम् इत्यनेन हस्य घकारः विकल्पेन, होढः इत्यनेन हस्य ढकारः। ततः परं झषस्ततोर्धोधः इति सूत्रेण द्रोघधा द्रोढधा इति जातम्। ततः परं द्रोघधा इति दशायां झलां झषि इति घकारस्य गकारे कृते द्रोघधा, द्रोढधा इत्यत्र ष्टुनाष्टुः इति ढकारस्य ढकारे कृते ढोढे लोपः इति अत्र पूर्वढकारस्य लोपे कृते द्रोढा। इदानीं समस्या कुत्र भवति? द्रोहता इति दशायां नित्यवीप्सयोः इति अष्टमिकद्वित्वोपकरणस्य सूत्रं, होढः इति त्रैपादिकं, वाद्मुहमुहश्नुहश्निहाम् इति वैकल्पिकं त्रैपादिकम् इति तृतीयमपि जुगपत् प्रवर्तते। तत्र
नित्यवीक्षयोः इति सपादसप्ताध्यायीगतसूत्रं खलु, अतः तदेव प्रवर्तेत। तर्हि किं भवति, आदौ द्रोहता इति दशायामेव द्वित्वं क्रियते। द्वित्वे कृते इदानीम् एकत्र घकारादेशः अपरत्र ढकारादेशः इति कृत्वा द्रोग्धा द्रोढा द्रोढा द्रोग्धा इति रूपद्वयम् अनिष्टं प्रवर्तितुमर्हति। अत्र उच्यते पूर्वत्रासिद्धीयम् अद्विर्वचने। द्वित्व भिन्ने कर्तव्ये एव पूर्वत्र असिद्धम्। नाम त्रैपादिकं सूत्रम् अष्टमिक द्वित्व प्रकरणं प्रतिषिद्धम् अन्यत्र असिद्धम् इति अस्या परिभाषाया अर्थः। तेन अष्टमिक द्वित्व प्रकरणं यदस्ति तत्तु त्रिपाद्याः प्रवृत्तेः परमेव प्रवर्तते इति स्थानचतुष्टयमस्ति, यत्र पूर्वत्रासिद्धम् इत्यस्य संकोचः। एवञ्च पूर्वत्रासिद्धम् इत्यस्य इत्थं प्रकारचतुष्टयेन प्रवृत्तिः सपादसप्ताध्यायी त्रिपाद्योः विरोधे सपादसप्ताध्यायी प्रवृत्तिः, त्रिपाद्याः प्रवृत्तेः परं सपादसप्ताध्यायी प्रवृत्तिः न, त्रिपादी सूत्रेषु विरोधे पूर्व प्रवृत्तिः न परस्य, त्रिपाद्याः सूत्रेषु परस्य प्रवृत्तेः परं पूर्वस्य प्रवृत्तिर्न। निषेधकम् एकं संकोच नियामकम् एकं निषेधकं भगवता पाणिनिना उच्चारितम्, अन्यच्च भगवता पाणिनिना अनुच्चारितमपि। इदं स्थानचतुष्टयं यद् इदानीमेव अस्माभिः आलोचितं तत् तत्र संकोचः अस्ति अस्य नियमस्य। इदानीम् अस्माभिः आरम्भे इमे विषयाः आलोचनीयाः इति चिन्तितमासीत्। तर्हि साररूपेण इदं सूत्रं तावत् अधिकारसूत्रम् इति वक्तुं शक्यते। शास्त्रमसिद्धं कार्यमसिद्धं, शास्त्रमसिद्धम् इत्युक्ते स्वतः एव कार्यमसिद्धं भवति। शास्त्रमसिद्धम् इति पक्षः आद्रियते। कुत्र कथं प्रवृत्तिः नाम एवं प्रकार चतुष्टयेन प्रवृत्तिः इति अस्माभिः उक्तम्। अप्रवृत्तिरपि दर्श्यते एवं रूपेण। पुनश्च निषेधः कुत्र कुत्र अस्ति इति सामान्यतः अस्य सारः। इदानीम् अस्य सूत्रस्य संगणकीय प्रक्रमदृष्ट्या नाम कंप्यूटर प्रोग्रामिंग दृष्ट्या अत्यन्तं महत्त्वमस्ति। तत्र किं भवति, अष्टाध्याय्याम् इयं प्रक्रिया आश्रिता अस्ति भगवता पाणिनिना। एकं सूत्रम् एकस्य पदस्य साधने प्रतिसोपानम् आरम्भतः सर्वेषां सूत्राणां परीक्षणं क्रियते। उदाहरणार्थं तद्भिस् इति अस्माभिः दर्शितं। तत्र तद्भिस् इति दशायां त्यदादीनाम् अह इति सूत्रं प्रवर्तते। त्यदादीनाम् अह इति सूत्रस्य प्रवृत्तेः परं तभिस् इति जातम्। इदानीं पुनरपि प्रथमतः नाम वृद्धिरादैच् इति सूत्रम् आरभ्य सर्वेषां सूत्राणां प्रवृत्तौ अवकाशः अस्ति वा न वा इति परीक्षणीया भवति। तत्र दृश्यते अतोभिस ऐस् इति सूत्रस्य प्रवृत्तिः सम्भवति। अत्र त्यदादीनाम् अह इति परसूत्रं तस्य प्रवृत्तेः परमेव अतोभिस ऐस् इति प्रवर्तते। अतः एकं प्रतिस्वपानं सर्वेषामपि सूत्राणाम् अवकाशः परीक्षणीयः भवति। एतत् लूप् इति कथ्यते संगणकीय भाषायां लूप्। किन्तु तर्हि प्रक्रियायां कियत् गौरवं स्यात् नाम प्रतिसोपानं सर्वेषां सूत्राणां प्रवृत्तिः अवकाशः परीक्षणीयः भवति। एतत् कियत्पर्यन्तं न्यूनीकर्तुं शक्यते इति दृष्ट्या एव भगवता पाणिनिना एतत् पूर्वत्रासिद्धम् इति सूत्रं रचितं। तत्र किं क्रियते, त्रिपाद्याः पूर्वं यावत् सर्वेषां सूत्राणां परीक्षणे आवृत्तिप्रक्रिया आश्रियते। एकवारं त्रिपाद्याः पूर्वं यावत् यानि सूत्राणि सन्ति नाम अष्टमाध्यायस्य पादपर्यन्तं यानि सूत्राणि सन्ति तेषां सर्वेषां सूत्राणां प्रवृत्तिः यदा सम्भवति ततः परमेव त्रिपादी सूत्राणां परीक्षणं क्रियते। ततः पूर्वं न क्रियते। त्रिपादी सूत्राणां यदा प्रवृत्तिः एकस्य भवति ततः परं पुनः सपादसप्ताध्याय्याः परीक्षा एव नापेक्षिता। पुनश्च त्रिपाद्यामपि पूर्वं प्रति परमसिद्धम् इति कृत्वा एकवारं त्रिपाद्यां परसूत्रं प्रवृत्तं चेत् पुनः पूर्वसूत्रस्यापि
अवकाशः न परीक्षणीयः कुर्वन्ति इत्यत्र अस्माभिः दृष्टम् अनुस्वारस्य ययि परसवर्णे इत्यनेन नत्वे कृते अनुस्वारस्य नकारे कृते पुनः अस्तित्वाङ्गो व्यवायति इत्यस्य प्रवृत्तिः न सम्भवति अतः तत्र आवृत्तिप्रक्रियायाः नाशं करोति भगवान् पाणिनिः इति अत्यन्तं महत्त्वमस्ति सङ्गणकीयप्रक्रमदृष्ट्यापि अस्य सूत्रस्य एवञ्च अस्माभिः पूर्वत्रासिद्धम् इत्यस्य अस्माकं ज्ञानानुसारं यथा मति अस्माभिः अत्र चर्चा प्रस्तुता अस्मिन् प्रसङ्गे अहं मम आचार्यान् आचार्य कंदाळ वेङ्कटरामकृष्णमाचार्यः महोदयान् विशेषतः स्मरामि एतान् सर्वानपि अंशान् ते अत्यन्तं यत्नेन मां बोधितवन्तः अत्यन्तं प्रयासेन मां बोधितवन्तः मां बालिशमपि अतः तेषामहं कृतज्ञः अस्मि तेषां चरणकमलयोः प्रणामान् समर्पयामि एवम् एतावत्पर्यन्तम् अस्य विषयस्य श्रवणार्थं ये भवन्तः अत्र उपस्थिताः सन्ति सर्वेषां कृते अहं कृतज्ञतां विज्ञापयामि।